येनेदं विश्वं जगतो बभूव येनेदं विश्वं जगतो बभूव येनेदं विश्वं जगतो बभूव येनेदं विश्वं जगतो बभूव येनेदं विश्वं जगतो बभूव। एदेवापि मघतो जातवेदाः एदेवापि मघतो जातवेदाः एदेवापि मघतो जातवेदाः एदेवापि मघतो जातवेदाः एदेवापि मघतो जातवेदाः। येनेदं विश्वं जगतो बभूव एदेवापि मघतो जातवेदाः। तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुश्चन्द्रमास्तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुश्चन्द्रमास्तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुश्चन्द्रमास्तन्मे मन शिवसङ्कल्पमस्तु। तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुश्चन्द्रमास्तन्मे मन शिवसङ्कल्पमस्तु। येन जौ पृथिवी चान्तरिक्षं च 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 ये पर्वता प्रदिशो दिशश्च ये पर्वता प्रदिशो दिशश्च ये पर्वता प्रदिशो दिशश्च ये पर्वता प्रदिशो दिशश्च ये पर्वता प्रदिशो दिशश्च। येन जौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च। येनेदं जगद्व्याप्तं प्रजानान् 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 तन्मे मन शिवसङ्कल्पमस्तु। येनेदं जगद्व्याप्तं प्रजानान् तन्मे मन शिवसङ्कल्पमस्तु। ये मनोहृदयं ये च देवा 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 ये दिव्या आपो ये सूर्यरश्मिः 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 ये दिव्या आपो ये सूर्यरश्मिः। ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः। ते श्रोत्रे चक्षुषी सञ्चरन्तन् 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 तन्मे मन शिवसङ्कल्पमस्तु। ते श्रोत्रे चक्षुषी सञ्चरन्तन् तन्मे मन शिवसङ्कल्पमस्तु। अचिन्त्यं चाप्रमेयं च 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 व्यक्ताव्यक्तपरं च यत् अचिन्त्यं चाप्रमेयं च व्यक्ताव्यक्तपरं। परं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं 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 तन्मे मनः शिवसङ्कल्पमस्तु। सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। एका च दश च शतं च सहस्रं चायुतं च एका च दश च शतं च सहस्रं चायुतं च एका च दश च शतं च सहस्रं चायुतं च एका च दश च शतं च सहस्रं चायुतं च एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं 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 च तन्मे मनः शिवसङ्कल्पमस्तु। नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु। नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु। ये पञ्च पञ्चादश शतगुं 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 सहस्रमयुतं न्यर्बुदं च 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 ये पञ्च पञ्चादश शतगुं सहस्रमयुतं न्यर्बुदं च ते अग्निचित्तेष्ठकास्तागुं शरीरं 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 तन्मे मनः शिवसङ्कल्पमस्तु। ते अग्निचित्तेष्ठकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास् यस्य योनिं परिपश्यन्ति धीरास् यस्य योनिं परिपश्यन्ति धीरास् यस्य योनिं परिपश्यन्ति धीरास् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु। यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु। यस्यैतं धीरा पुनन्ति कवयो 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 ब्रह्माणमेतं त्वा वृणुतमिन्दुं ब्रह्माणमेतं त्वा वृणुतमिन्दुं ब्रह्माणमेतं। ब्रह्माणमेतं त्वा वृणुतमिन्दुं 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 यस्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमञ्जौराकाशं स्थावरं जङ्गमञ्जौराकाशं स्थावरं जङ्गमञ्जौराकाशं स्थावरं जङ्गमञ्जौराकाशं स्थावरं जङ्गमञ्जौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु स्थावरं जङ्गमञ्जौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु।